शक्ति आदि शक्ति धरस्मितम् तत्त्वं यस्य महत्सूक्ष्मं मानं दोवेति संशयः ज्ञातुर्ज्ञानं स्वरूपं स्यान्न गुणोनापि चक्रिया यदि स्वस्य स्वरूपेण वैशिष्ट्यमनवस्तीतिः दुर्गे भर्ग संसर्गे सर्वभूतात्मवर्तने निर्ममे निर्मले नित्ये नित्यानन्दपदे शिवा शिवा भवानी रुद्राणी जीवात्मपरिशोधिनी अम्बाम्बिका मातंगी पाहि मां पाहि मां शिवा दृश्यते विषयाकारा ग्रहणे स्मरणे च दीहि प्रज्ञा विषयतादात्म्यम् एवं साक्षात् प्रदृश्यते परिणामो यथा स्वप्नः सूक्ष्मस्य स्थूलरूपतः जाग्रत् प्रपञ्च एषस्य तथेश्वर महाचितः विकृति सर्वभूतानि प्रकृति दुर्गदेवता सतः पादस्थ योराद्या त्रिपादीनीयते परा भूतानामात्मनसज्ञे संहृतौ च तथात्मनि प्रभेवे देवता श्रेष्ठा संकल्पानारा यथा मतिः यस्याष्टकं मिदं पुण्यं प्रातरुद्धाय मानवः पठेत् अन्यया भक्त्या सर्वान् कामानवाप्नुयात्। उद्वपयतु न शक्ति आदिशक्ति धरस्मितम् तत्त्वं यस्य महत्सूक्ष्मं मानं दोवेति संशयः ज्ञातुर्ज्ञानं स्वरूपं स्यान्न गुणोनापि चक्रिया यदि स्वस्य स्वरूपेण वैशिष्ट्यमनवस्तीतिः दुर्गे भर्ग संसर्गे सर्वभूतात्मवर्तने निर्ममे निर्मले नित्ये नित्यानन्दपदे शिवा शिवा भवानी रुद्राणि जीवात्मपरिशोधिनी अम्बाम्बिका मातंगी पाहि मां पाहि मां शिवा दृश्यते विषयाकारा ग्रहणे स्मरणे च दीहि प्रज्ञा विषयतादात्म्यम् एवं साक्षात् प्रदृश्यते परिणामो यथा स्वप्नः सूक्ष्मस्य स्थूलरूपतः जाग्रत् प्रपञ्च एषस्य तथेश्वर महाचितः विकृति सर्वभूतानि प्रकृति दुर्गदेवता सतः पादस्थ योराद्या त्रिपादीनीयते परा भूतानामात्मनसज्ञे संहृतौ च तथात्मनी
प्रभवि देवता श्रेष्ठा संकल्पानारा यथामतिः यस्याष्टकं मिदं पुण्यं प्रातरुद्धाय मानवः पठेत् अन्यया भक्त्या सर्वान् कामानवाप्नुयात्। उद्वप्पयतु न शक्ति आदिशक्ति धरस्मितम् तत्त्वं यस्य महत्सूक्ष्मं मानं दोवेति संशयः ज्ञातुर्ज्ञानं स्वरूपं स्यान्न गुणो नापि च क्रिया यदि स्वस्य स्वरूपेण वैशिष्ट्यमनवस्तीतिः दुर्गे भर्ग संसर्गे सर्वभूतात्मवर्तने निर्ममे निर्मले नित्ये नित्यानन्दपदे शिवा शिवा भवानी रुद्राणि जीवात्मपरिशोधिनी अम्बाम्बिकमातङ्गी पाहि मां पाहि मां शिवा। दृश्यते विषयाकारा ग्रहणे स्मरणे च दीः प्रज्ञा विषयतादात्म्यम् एवं साक्षात् प्रदृश्यते परिणामो यथा स्वप्नः सूक्ष्मस्य स्थूलरूपतः जाग्रत्प्रपञ्च एषस्य तथेश्वरमहाचितः विकृति सर्वभूतानि प्रकृति दुर्गदेवता सतः पादस्थ योराद्या त्रिपादीनीयते परा भूतानामात्मनसज्ञे संहृतौ च तथात्मनि प्रभेवे देवता श्रेष्ठा संकल्पानारा यथामतिः यस्याष्टकं मिदं पुण्यं प्रातरुद्धाय मानवः पठेत् अन्यया भक्त्या सर्वान् कामानवाप्नुयात्। उद्वप्पयतु न शक्ति आदिशक्ति धरस्मितम् तत्त्वं यस्य महत्सूक्ष्मं मानं दोवेति संशयः ज्ञातुर्ज्ञानं स्वरूपं स्यान्न गुणो नापि च क्रिया यदि स्वस्य स्वरूपेण वैशिष्ट्यमनवस्तीतिः दुर्गे भर्ग संसर्गे सर्वभूतात्मवर्तने निर्ममे निर्मले नित्ये नित्यानन्दपदे शिवा शिवा भवानी रुद्राणि जीवात्मपरिशोधिनी अम्बाम्बिकमातङ्गी पाहि मां पाहि मां शिवा। दृश्यते विषयाकारा ग्रहणे स्मरणे च दीः प्रज्ञा विषयतादात्म्यम् एवं साक्षात् प्रदृश्यते परिणामो यथा स्वप्नः
सूक्ष्मस्य स्थूलरूपतः जाग्रत् प्रपञ्च एषस्य तथेश्वर महाचितः विकृति सर्वभूतानि प्रकृति दुर्गदेवता सतः पादस्थ यो राध्या त्रिपादीनीयते परा भूतानामात्मनसज्ञे संहृतौ च तथात्मनि प्रभेवे देवता श्रेष्ठा संकल्पानारा यथामतिः यस्याष्टकं मिदं पुण्यं प्रातरुद्धाय मानवः पठेत् अन्यया भक्त्या सर्वान् कामान् वाप्नुयात्।